श्रीचन्द्रस्तोत्रम्। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा
क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च
ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः। दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः। न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः। औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च। त्वमेव सर्वलोकानां माप्यायनकरः सदा। क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः। संवत्सराणां मासानां ऋतूनां तु तथैव च। ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः।
दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाये नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाये नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाये नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम नमश्चन्द्राय सोमाये नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानामाप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः औषधीपतये तुभ्यं रोहिणीपतये नमः इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रो बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति अहोरात्र कृतं पापं पठनादेव नश्यति द्विजराजो महापुण्यस्तारापतिर्विशेषतः
तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। नमश्चन्द्राय सोमाय नन्दवे कुमुदबन्धवे विलोहिताय शुभ्राय शुक्लाम्बरधराय च त्वमेव सर्वलोकानां माप्यायनकरः सदा क्षीरोद्भवाय देवाय नमः शङ्करशेखर। युगानां युगकर्ता त्वं निशानाथो निशाकरः संवत्सराणां मासानां ऋतूनां तु तथैव च ग्रहाणां च त्वमेकोऽसि सौम्यः सौम्यकरः प्रभुः। औषधीपतये तुभ्यं रोहिणीपतये नमः। इदं तु पठते स्तोत्रं प्रातरुत्थाय यो नरः दिवा वा यदि वा रात्रौ बद्धचित्तो हि यो नरः न भयं विद्यते तस्य कार्यसिद्धिर्भविष्यति। अहोरात्र कृतं पापं पठनादेव नश्यति। द्विजराजो महापुण्यस्तारापतिर्विशेषतः औषधीनां च यो राजा स सोमः प्रियतां मम। इति श्री चन्द्रस्तोत्रं सम्पूर्णम्।